श्रीगुरुभ्यो नमः। यतिपञ्चकम्। वेदान्तवाक्येषु सदा रमन्तो भिक्षान्नमात्रेण चतुष्टिमन्तः अशोकवन्तः करुणैकवन्तः कौपीनवन्तः खलु भाग्यवन्तः मूलं तरोः केवलमाश्रयन्तः पाणिद्वये भोक्तुममत्रयन्तः कन्दामपि स्त्रीमिव कुत्सयन्तः कौपीनवन्तः खलु भाग्यवन्तः देहाभिमानं परिहृत्य दूरादात्मानमात्मन्यवलोकयन्तः अहर्निशं ब्रह्मणि ये रमन्तः कौपीनवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिमन्तः स्वशान्तसर्वेन्द्रियवृत्तिमन्तः नान्तं न मध्यं न बहिः स्मरन्तः कौपीनवन्तः खलु भाग्यवन्तः पञ्चाक्षरं पावनमुच्चरन्तः पतिं पशूनां हृदि भावयन्तः भिक्षासनादिक्षु परिभ्रमन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनपञ्चरत्नस्य मननं याति यो नरः विरक्तिं धर्मविज्ञानं लभते नात्र संशयः इति श्रीमच्छङ्कराचार्यविरचितं कौपीनपञ्चकं यतिपञ्चकं सम्पूर्णं शुभम्।